इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्तः सेमवालः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी ऑस्ट्रेलियायाः प्रधानमन्त्री एन्थनी अल्बानी च द्वयोर्देशयोः मध्ये व्यापक रणनीतिक सहयोगं सुदृढं कर्तुं स्वकीयां प्रतिबद्धतां पुष्टीकृतवन्तौ। राष्ट्रिय सुरक्षा परामर्शदः अजीत डोभालः प्रधानमन्त्रिणा नरेन्द्र मोदिना सह मिलितवान्। रक्षा सचिवः गोविन्द मोहनः च राज्याणां मुख्य सचिवैः सह श्वः भविष्यमाणाय मॉक ड्रिल इत्यस्मै उपवेशनं कृतवान्। आतंकवाद विरुद्ध युद्धे भारतस्य समर्थनाय अमेरिकादेशः सर्वविध प्रयत्नं करिष्यतीति उक्तवान् संयुक्तराज्य प्रतिनिधिसभायाः अध्यक्षः माइक जॉन्सनः। विदेशमन्त्री डॉक्टर एस जयशंकरः प्रोक्तवान् यत् प्रतिभायाः वैश्विकानुरोधः सुदृढः अस्ति, अपि च एतस्य आपूर्तयेः भारतस्य स्थितिः सुदृढा अस्ति। अपि च भारतीय ऋतुविज्ञान विभागः आगामिषु 2/3 दिवसेषु गुजराते राजस्थाने च तीव्रवायुवाहेन सह प्रचण्डवृष्टेः अनुमानं व्यक्तीकृतवान्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य ऑस्ट्रेलियायाः प्रधानमन्त्रिणा एन्थनी अल्बानी इत्यनेन सह वार्तां विधाय तस्मै द्वितीय ऐतिहासिक कार्यकालाय वर्धापनम् अयच्छत्। वार्तावधौ उभावेव प्रधानमन्त्रिणो द्वयोर्देशयोः मध्ये व्यापक रणनीतिक सहयोगं सुदृढं कर्तुं स्वकीयां प्रतिबद्धतां पुष्टीकृतवन्तौ। उभौ अवदतां यत् 5 वर्षाणां स्वकीय कार्यकालावधौ व्यापक रणनीतिक व्यवहारेण विभिन्नक्षेत्रेषु सुदृढसहयोगः विकसितोऽभवत्। द्वावेव नेतारौ विपक्षीय सम्बन्धान् सुदृढं कर्तुं भारतीय मूलस्य प्रवासिभिः निर्वोढायां भूमिकायां बलं प्रायच्छताम्। उभौ एव पारस्परिकहितानां क्षेत्रीयेषु वैश्विकेषु च प्रकरणेषु विचाराणाम् आदाने प्रदाने कृतवन्तौ। अपि च एकस्य स्वतन्त्रस्य स्थिरस्य नियमाधारितस्य समृद्धस्य च हिन्द प्रशान्तस्य समर्थनं कुर्वन्तौ सम्मिल्य कार्यं कर्तुं स्वकीयां प्रतिबद्धतां पुनरुच्चारितवन्तौ। श्री मोदी अस्य वर्षस्य अन्ते भारते समायोक्ष्यमाणे वार्षिक शिखर सम्मेलने क्वाड शिखर सम्मेलने च भागं भजितुं प्रधानमन्त्रिणे अल्बानी इत्यस्मै भारतयात्रां विधातुम् आमन्त्रितम् अकरोत्। केन्द्रीय गृहसचिवः गोविन्द मोहनः अद्य दृश्य संवादमाध्यमेन राज्याणां केन्द्रशासितप्रदेशानां च मुख्यसचिवैः सह उपवेशनम् अकरोत्। उपवेशने नागरिक सुरक्षायाः महानिदेशकैः राष्ट्रिय आपद प्रतिक्रियाबलेन च सह राष्ट्रिय राजधान्याम् अनेके वरिष्ठाधिकारिणः भागम् अभजन्। यः केन्द्रं राज्यसर्वकारान् देशे नागरिकरक्षासज्जानां मूल्याङ्कनं कर्तुं मॉक ड्रिल इत्यस्य आयोजनाय अकथयत्। अस्य अभ्यासस्य योजना ग्रामीणस्तरं यावत् विनिर्मिता अस्ति। अस्माकं संवाददाता संसूचितवान् यत् नागरिकरक्षाभ्यासस्य उद्देश्यं विभिन्न नागरिकरक्षोपायानां परिचालनस्य प्रभावात्मकतायाः समन्वयनस्य आकलनं करणीयमस्ति। पहलगाम आतङ्क्याक्रमणस्य अनन्तरम् उच्चस्तरीय समागमस्य शृङ्खलायाः राष्ट्रिय सुरक्षा परामर्शदः अजीत डोभालः अद्य नवदिल्ली नगरे स्वनिवासस्थाने प्रधानमन्त्रिणा श्री नरेन्द्र मोदिना सह मिलितवान्। यः रक्षा सचिवः राजेश कुमार सिंहः प्रधानमन्त्रिणा सह सम्पर्कं कृतवान् आसीत्। ततः पूर्वं वायुसेना प्रमुखः एयर चीफ मार्शल अमरप्रीत सिंहः अपि श्रीमोदिना सह समागमं कृतवान्। अवधेयमस्ति यत् इतः पूर्वं नौसेना प्रमुखेन एडमिरल दिनेश के त्रिपाठी इत्यनेन अथ सेना प्रमुखेन जनरल उपेन्द्र द्विवेदिना सह पृथक्तया संगोष्ठी जाता आसीत्। आतंकवाद विरुद्ध युद्धे भारतस्य समर्थनाय अमेरिकादेशः सर्वविध प्रयत्नं करिष्यति इति संयुक्तराज्य प्रतिनिधिसभायाः अध्यक्षः माइक जॉन्सनः उक्तवान्। सः उक्तवान् यत् भारतदेशः अमेरिकादेशस्य अतीव महत्त्वपूर्णः सहयोगी वर्तते। भारत अमेरिकादेशयोः व्यापारसन्धीनां विषये अपि सः उक्तवान्। द्वयोः राष्ट्रयोः मध्ये व्यापारवार्ता सामञ्जस्य स्थापनस्य कार्यं करिष्यति इत्यपि स आशां प्रकटितवान्। श्री जॉन्सनः उक्तवान् यत् पहलगाम आतंकवाद आक्रमणस्य
अनन्तरं ट्रम्प प्रशासनेन भारतस्य आतङ्कवादविरुद्धयुद्धस्य समर्थनं प्रकटितम्। यस्मिन् आक्रमणे 26 जनानां प्राणाः कालग्रासभूताः, अन्ये च केचन जनाः व्रणिताः अभवन्। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। विदेशमन्त्री डॉक्टर एस जयशंकरः प्रोक्तवान् यत् प्रतिभायाः वैश्विकानुरोधः सुदृढः अस्ति, अपि च एतस्य आपूर्तये भारतस्य स्थितिः सुदृढा अस्ति। अद्य नवदिल्ल्यां गति इत्यस्य शुभारम्भावसरे कथयन् डॉक्टर जयशंकरः प्रावोचत् यत् वैश्विककार्यस्थलस्य कार्यबलस्य च उद्भवकारणेन विदेशेषु अवसरान् अभिलक्ष्य समधिकं ध्यानं प्रदातव्यम्। मन्त्रिवर्यः अकथयत् यत् सर्वकारेण समकालीनयुगे भारतीयकार्यबलानि अधिकोत्पादकं विधातुं कौशलप्रशिक्षणस्य व्यावसायिकशिक्षायाः च प्रयासानाम् एका शृङ्खला समारब्धा अस्ति। भारतीय ऋतुविज्ञानविभागः आगामिषु 2-3 दिवसेषु गुजराते राजस्थाने च तीव्रवायुवाहेन सह प्रचण्डवृष्टेः अनुमानं व्यक्तीकृतवान्। आकाशवाण्या सह जाते संवादे वरिष्ठ ऋतुवैज्ञानिकः आर.के. जेनामणि इत्यसौ अकथयत् यत् पश्चिम हिमालयक्षेत्रेषु झांझावातेन विद्युत्पातेन च सह ऋतोः समाना एव स्थितिः द्रक्ष्यते। संयुक्तराष्ट्रसुरक्षापरिषत् पिहितद्वारसत्रे पहलगाम आतङ्कवाद्याक्रमणस्य विषये पाकिस्तानदेशेन प्रश्न पृच्छामकरोत्। भारत-पाकिस्तानयोः मध्ये वर्धमानस्य विद्वेषभावस्य मध्ये इदम् अधिवेशनम् अभवत्। प्राप्तसूचनानुसारं संयुक्तराष्ट्रसङ्घस्य अनेके सदस्याः पाकिस्तानस्य आलोचनां कृतवन्तः। अथाक्रमणे पाकिस्तानस्य आतङ्कवादी समूहस्य लश्करे तैयबा इत्यस्य भूमिकायाः विषये चिन्ताम् अपि उत्थापितवन्तः। संयुक्तराष्ट्रसङ्घस्य अध्यक्षेण इवाञ्जेलोस सेकेरिस इत्यनेन उक्तं यत् सभैषा बहुत्पादिका सहायिका च आसीत्। सः शान्तेः प्रतिस्थापनाय संयुक्तराष्ट्रसुरक्षापरिषदः पात्रतां सबलं प्रतिपादितवान्। जघन्य पहलगाम आतङ्की आक्रमणे पीडितैः सह एकतां प्रकटयितुं विश्वे भारतीयसमुदायाः शान्तिपूर्णसभाः प्रार्थनासभाः च निरन्तरं कुर्वन्ति। इमानि वैश्विकप्रदर्शनानि हिंसायाः एकीकृतनिन्दाम्, आतङ्कवादस्य सम्मुखे शान्तेः न्यायस्य च समाह्वानं प्रतिबिम्बयन्ति। संयुक्तराष्ट्रसङ्घस्य जॉर्जिया देशस्य भारतीयसमुदायेन अटलाण्टा-नगरे आतङ्कविरोधी सभायाः आयोजनं कृतम्, यत्र हि अमेरिकी कांग्रेस् सदस्यः रिच मेककार्मिकः अपि आतङ्कवादस्य निन्दां कृत्वा आतङ्कवादी हिंसायाः निवारणे अन्ताराष्ट्रिय एकतायाः आवाहनं कृतवान्। शिकागो-नगरे शॉमबर्ग नगरस्य नेशनल इंडिया केन्द्रे अनेक भारतीयसङ्घानाम् उपस्थितौ एकः महान् समागमः अभवत्, यत्र भारतीय महावाणिज्यदूतः सोमनाथ घोषः एकतायाः स्मरणस्य सङ्कल्पस्य च सन्देशं प्रदत्तवान्। न्यूयॉर्क नगरे सेंट मेरी ऑर्थोडॉक्स चर्च मध्ये गभीरप्रार्थना समागमः अभवत्। एवमेव स्पेन देशे, कनाडा देशे, स्वीडन देशे च तत्तद्देशीया पहलगामाक्रमणे पीडितेभ्यः शोकं प्रकटयितुम् आतङ्कवादविरुद्धं भारतस्य समर्थनाय सभाः अभवन्। मुख्यवार्ताः पुनरेकदा। प्रधानमन्त्री नरेन्द्रमोदी ऑस्ट्रेलियायाः प्रधानमन्त्री एन्थनी अल्बानी च द्वयोर्देशयोर्मध्ये व्यापकरणनीतिकसहयोगं सुदृढं कर्तुं स्वकीयां प्रतिबद्धतां पुष्टीकृतवन्तौ। राष्ट्रियसुरक्षापरामर्शदः अजीत डोभालः प्रधानमन्त्रिणा नरेन्द्रमोदिना सह मिलितवान्। रक्षासचिवः गोविन्दमोहनः च राज्याणां मुख्यसचिवैः सह श्वः भविष्यमाणाय मॉक ड्रिल इत्यस्मै उपवेशनं कृतवान्। विदेशमन्त्री डॉक्टर एस जयशंकरः प्रोक्तवान् यत् प्रतिभायाः वैश्विकानुरोधः सुदृढः अस्ति, अपि च एतस्य आपूर्तये भारतस्य स्थितिः सुदृढा अस्ति इति वार्ताः।